परम पूज्य आदरणीय संत श्री बजरंगदास जी बापा को समर्पित यह गीत उनके 50वीं पुण्यतिथि के पावन अवसर पर उनके श्री चरणों में श्रद्धा पूर्वक अर्पित किया गया है। आप सभी से निवेदन है कि इस गीत को लाइक करें, शेयर करें, सब्सक्राइब करें और कमेंट में जय हो बापा सीताराम अवश्य लिखे। अस्माकं देशभक्त संत परम पूज्य आदरणीय संत श्री बजरंगदास जी बापाच संस्कृत में अद्यतः 50 वर्ष पूर्व मया 7 वर्ष पर्यंत परम पूज्यस्य आदरणीयस्य संत श्री बजरंगदास जी बापस्य साक्षात् सानिध्यं प्राप्तं तस्य पवित्र स्मृत्या सह बापस्य 50 पुण्यतिथौ एतद् गीतं विविध भाषांचु तस्य श्रीचरणयोः समर्पयामि। सर्वेभ्यः रोचेत इति मम प्रार्थना। अस्माकं देशभक्तः सन्तः परम पूज्यः सन्तः श्री बजरंगदास जी बापा बगदाना। गीत प्रस्तुति भरत भाई पी मेहता, जन्म ग्राम वलावड़, वर्तमान निवास सीहोर गुजरात। गीतस्य आरंभ। मया सन्तः दृष्टा मया सन्तः दृष्टा। अस्माकं राष्ट्रप्रेमी संत परम पूज्य आदरणीय संत श्री बजरंगदास जी बापा का संस्कृत भाषा में गीत। गीत का शब्द है मया संताः दृष्टाः, मया संताः दृष्टा। मया संतः दृष्टा, मया संतः दृष्टा। बजरंगदास बापा सदृशा संतः दृष्टा। बजरंगदास बापा सदृशा संतः दृष्टा। सर्वेभ्यः निराला प्रियः सन्तः दृष्टा। सर्वेभ्यः निराला प्रियः सन्तः दृष्टा। येन बालकेभ्यः सत्यः स्नेहः दत्तः, येन बालकेभ्यः सत्यः स्नेहः दत्तः। येन जनानां हितकार्याणि कृतानि, येन जनानां हितकार्याणि कृतानि। मया सन्तः दृष्टा, मया सन्तः दृष्टा। जगदानादेशीया सत्यः सन्तः दृष्टा। जगदानादेशीयः सत्यः सन्तः दृष्टा। सर्वेभ्यः निराला प्रियः सन्तः दृष्टा। सर्वेभ्यः निराला प्रियः सन्तः दृष्टा। येन देशप्रेम्णः सन्देशः दत्तः, येन देशप्रेम्णः सन्देशः दत्तः। येन राष्ट्रप्रेम्णिं सर्वम् अर्पितम्, येन राष्ट्रप्रेम्णिं सर्वम् अर्पितम्। मया सन्तः दृष्टा, मया सन्तः दृष्टा। बगड नदी प्रदिशीया सन्तः दृष्टा। बगड नदी प्रदेशीयाः सन्तः दृष्टा। सर्वेभ्यः निरालाः प्रियाः सन्तः दृष्टा। सर्वेभ्यः निरालाः प्रियाः सन्तः दृष्टा। येन सीतारामः घोषः दत्तः,
येन सीताराम न घोष दत्त येन राम रोटिया आधार दत्त येन राम रोटिया आधार दत्त मया संत दृष्टा मया संत दृष्टा दगडेश्वर प्रदेशिया सत्य संत दृष्टा दगडेश्वर प्रदेशिया सत्य संत हत्ता सर्वेभ्यः निराला प्रिया संत दृष्टा सर्वेभ्यः निराला प्रिया संत दृष्टा येन संत भक्तेभ्यः मानः दत्त येन संत भक्तेभ्यः मानः दत्त येन भरत पे उत्तमः भावः दत्त येन भरतयपि उत्तम भावः दत्त मया सन्तः दृष्टाः मया सन्तः दृष्टा मया सन्तः दृष्टा मया सन्तः दृष्टा भगदालवरुचि सदृशा सन्तः दृष्टा भगदालवरुचि सदृशा सन्तः दृष्टा सर्वेभ्यः निराला प्रिया सन्तः दृष्टा सर्वेभ्यः निराला प्रिया सन्तः दृष्टा बजरंगदास बापा सदृशा सन्तः दृष्टा बजरंगदास बापा सदृशा सन्तः दृष्टा बजरंगदास बापा सदृशा सन्तः दृष्टा ओम श्री गणेशाय नमः. श्री राम पंचायताय नमः. श्री शिव पंचायताय नमः. श्री कृष्ण मंडलाय नमः. परम पूज्य आदरणीयस्य संत श्रेष्ठस्य बजरंगदासजी बापा महाभागस्य पावन चरणयो सादरम अनंत कोटि प्रणाम. सभी को जय हो बापा सीताराम.